ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 11 श्लोका 8। हिरण्यपूर्वः कशिपुः किल एकः किलैकः हिरण्यपूर्वः कशिपुः किलैकः हिरण्यपूर्वः कशिपुः किलैकः परहिरण्याक्ष परोहिरण्याक्ष इति प्रतीतः परोहिरण्याक्ष इति प्रतीतः हिरण्यपूर्वः कशिपुः किलैकः परोहिरण्याक्ष इति प्रतीतः हिरण्यपूर्वः कशिपुः किलैकः परोहिरण्याक्ष इति प्रतीतः उभौ भवन्नाथम् अशेषलोकम् भवन्नाथम् उभौ भवन्नाथमशेषलोकम् रुषा न्यरुन्धाम् निजवासना अंधौ रुषा न्यरुन्धाम् निजवासनांधौ उभौ भवन्नाथमशेषलोकम् रुषा न्यरुन्धाम् निजवासनांधौ हिरण्यपूर्वः कशिपुः किलैकः परोहिरण्याक्ष इति प्रतीतः हिरण्यपूर्वः कशिपुः किलैकः परोहिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषा न्यरुन्धाम् निजवासनांधौ हिरण्यपूर्वः कशिपुः किलैकः परोहिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषा न्यरुन्धाम् निजवासनांधौ हिरण्यपूर्वः कशिपुः किलैकः परोहिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषा न्यरुन्धाम् निजवासनांधौ हिरण्यपूर्वः कशिपुः किलैकः परोहिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषा न्यरुन्धाम् निजवासनांधौ हिरण्यपूर्वः कशिपुः किलैकः परोहिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषा न्यरुन्धाम् निजवासनांधौ।